देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निष्टराष्ट्रं धारयतां ध्रुवं पर्वतदिवाविताजलिः इन्द्रैवेव ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभिरिष्टप्रदन्यतः अधरे सन्दृशत्रवः इन्द्रैव वत्रः तिष्ठा मुहूर्तोऽस्तु दुःप्रतिष्ठितमस्तु चिन्तयन्तदेवाः तां विश्वरूपा पशवो पतन्ति सानो मन्त्रेषमूर्जन्दुमानाध्ययनर्वागस्मानुपतिष्ठतितो सुमुहूर्तोऽस्तु दुःप्रतिष्ठितमस्तु सद्य मित्रं देवं यत्तधेयन्नोऽस्तु अनुराधानकृशा वर्धयन्तः सदञ्जीवेम सरदस्य वीराः समस्त जगदक्षेद्वारा श्री परमेश्वर प्रीत्यर्थम शुभे दिने शोभने मुहूर्ते ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिवृष्टिसंवत्सराणां मध्ये विश्वावसुनाम संवत्सरे उत्तरायणे हेमन्तऋतौ मकरमासे अद्य शुक्लपक्षे प्रथमायां शुभतिथवासरः इंदुवासरयुक्तायां उत्तराषाढानक्षत्रयुक्तायां शुभयोगशुभकरणे एवं विशेषविशिष्टायां अस्यां प्रथमायां शुभतिथौ आसेतु हिमाचल अन्तर्वर्तिनां सर्वेषां भारतीयानां भक्तमहाजनानां तत्र तत्र कुटुम्बे विद्यमानानां पत्नीपुत्रपरिवारसमेतानां सर्वेषां क्षेमस्थैर्यवीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् आयुष्मते सत्सन्तानसमृद्ध्यर्थं समस्तमङ्गलावाप्त्यर्थं समस्तदुरितोपशान्त्यर्थं सर्वेषां भक्तमहाजनानां शरीरे वर्तमानवर्तिष्यमानसमस्तरोगपीडापरिहारद्वारा क्षिप्रारोग्यप्राप्त्यर्थं पादादिशिरपर्यन्तं विद्यमानसर्वरोगनिवृत्तिद्वारा सम्पूर्ण आरोग्यप्राप्त्यर्थं वेदोक्तदीर्घायुष्यसिद्ध्यर्थं अपमृत्युदोषपरिहारार्थं सर्वारिष्टशान्त्यर्थं सर्वाभीष्टसिद्ध्यर्थं सर्वेषां सुखजीवनप्राप्त्यर्थं मनःशान्तिप्राप्त्यर्थं परैः कृतक्रियमाणकरिष्यमाणमन्त्रयन्त्रतन्त्र विषचूर्णप्रयोग आकर्षण वशीकरण मोहनस्तम्भन उच्चाटन बन्धनादिजनित समस्त उपद्रवनिवृत्त्यर्थं रवि अंगारक जीवार्की शुक्र सोम सौम्य राहुकेतु चारवसात् संजनित सर्वदोषनिवृत्त्यर्थम् आदित्यादीनां नवानां ग्रहाणाम् आनुकूल्यसिद्ध्यर्थं ये ये ग्रहाः शुभेतरस्थानेषु स्थिताः शुभस्थानेषु स्थिताश्च तेषां ग्रहाणाम् अत्यन्त अतिशयित शुभफलप्रदातृत्वसिद्ध्यर्थं सर्वेषाम् भक्तमहाजनानाम् आस्तिकमार्गे प्रवृत्तिसिद्ध्यर्थम् अस्मिन् देशे क्षामक्षोभनिवृत्त्यर्थं वापी कूप नदी नद तटाकादिषु जलसमृद्ध्यर्थं देशे सुभिक्षप्राप्त्यर्थं सर्वेषाम् आध्यात्मिक आदिभौतिक आदिदैविक नवनवजनित तापत्रयनिवृत्त्यर्थं विशेषतः कामाक्षम्बिका समेत श्री एकाम्बरेश्वर प्रसादसिद्ध्यर्थं प्रसादेन पूर्वोक्त समस्तविध फलावाप्त्यर्थं धर्मकार्येषु अचंचल निष्कपट भक्तिसिद्ध्यर्थं सर्वेषां सुखजीवनप्राप्त्यर्थं मनःशान्तिप्राप्त्यर्थं गृहे नित्यकल्याणसमृद्ध्यर्थं सपरिवार कामाक्षम्बिका समेत श्री एकाम्बरनाथ श्री स्वामी परिपूर्ण प्रसादसिद्ध्यर्थं कुंभाभिषेक प्रभृति एतक्षणपर्यन्तं समस्तविध प्रतिबन्धकनिवृत्त्यर्थं सर्व शिव वैष्णव शैव वैष्णव आलयेषु षट्काल पूजा निरंतर अनुष्ठानप्राप्त्यर्थं देशे सुभिक्षप्राप्त्यर्थम् अस्माकं प्रधानमन्त्रिणां सर्वानुकूल्यसिद्ध्यर्थम् अन्नपानादिसमृद्ध्यर्थं शत्रुबाधानिवृत्त्यर्थं सन्मङ्गलप्राप्त्यर्थं येभिर्ब्राह्मणैः सह अन्योन्यसाहाय्येन तैत्तिरीय यजुशाखान्तर्गत संहिता संपूर्ण जटापारायणाख्य मंगलकर्म करिष्ये आरंभ मुहूर्त लग्नापेक्षया आदित्यादीनां नवानां ग्रहाणाम् आनुकूल्यसिद्ध्यर्थं
ग्रहप्रीतिदानं च अद्य करिष्ये